स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं शन्नो अस्तु त्रिपदे शञ्चतुष्पदे ॐ शान्ति शान्ति शान्तिः ॐ सहस्रशीरुषा पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो वृत्वाच्च तिष्ठद्दशाङ्गुलं पुरुष एवेदकं सर्वं विश्वं पुरुष एवेदकं सर्वं यद्भूतं यच्च भव्यम् उतामृतत्वस्येषानः यदन्नेनातिरोहति एतावानस्य महिमातोज्जायागुश्च पुरुषः पादोऽस्य विश्वभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्त्वबुधैत्पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वं यक्रामतो शासनानशने अपि तस्मात् विराट जायता विराजो अधिपुरुषः स जातोऽत्यरिच्यता पश्चात् भूमिमतो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्मता वसन्तो अस्यासीदाज्यं ग्रीष्मयुद्धमः शरद्धविः